रसिकां तत्क्षान्ति संवर्धिनी पद्मालंकृत पाणि पल्लवयुगा पवमानस्वर्जनः पवित्रेण विचर्षणिः यप्पो दासपुनः कूले त्वत्पादपद्मं मयि सन्निधत्स्व नमः पद्मावत्यै ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಅತ್ಯಂತ ವೈಭವದಿಂದ ಪಾಂಚರಾತ್ರಾಗಮುಕ್ತ ಪ್ರಕಾರವಾಗಿ ಆಚರಿಸಲ್ಪಡ್ತಾ ಇದೆ. ಇಂತಹ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ನಾವೆಲ್ಲರೂ ಕೂಡ ತಾಯಿಯ ಪಾದಪದ್ಮಗಳನ್ನು ಆಶ್ರಯಿಸುತ್ತಾ ಜ್ಞಾನ ಭಕ್ತಿ ವೈರಾಗ್ಯವನ್ನು ಪ್ರಾರ್ಥಿಸುತ್ತಾ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ವೀಕ್ಷಿಸಿ ಕೃತಕೃತ್ಯರಾಗೋಣ. ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನೆ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸಿದ್ದಾರೆ. ಬಂದ ಭಕ್ತರಿಂದ ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಸಿದ್ದಾರೆ. ಎಲ್ಲ ಭಕ್ತರು ಬಹಳ ಭಕ್ತಿಯಿಂದ ಸ್ವಾಮಿಯ ಹಾಗೂ ತಾಯಿಯ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ತಾ ಇರುವಂತಹದ್ದು. ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯ ಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿಗಾಗಿ ನಡೆಸುವಂತಹ ಕಾರ್ಯಕ್ರಮ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನೆ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮ. ಅದಾದ ನಂತರ ಸ್ವಾಮಿಯ ಬಲಗೈಗೆ ಕಂಕಣ ಧಾರಣೆ ಹಾಗೂ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಎಡಗೈಗೂ ಕೂಡ ಕಂಕಣವನ್ನು ಕಟ್ಟುತ್ತಾರೆ. ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಯಜ್ಞೋಪವೀತವನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಬಹಳ ಭಕ್ತಿಯಿಂದ ಕನ್ಯಾದಾನ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಸೇರುವಂತೆ ಉದ್ದವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಮಧ್ಯದಲ್ಲಿ ತೆಂಗಿನಕಾಯಿಯನ್ನು ಇರಿಸಿ ಕೈಯಲ್ಲಿ ಮಂತ್ರಾಕ್ಷತೆ ಹಿಡಿದು ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ಕ್ಷೀರದಿಂದ ಅಭಿಷೇಕವನ್ನು ಆಚರಿಸಿ ನಂತರದಲ್ಲಿ ಆ ವಿಶಿಷ್ಟವಾದಂತಹ ಕನ್ಯಾದಾನ ಅನ್ನುವ ಕೈಂಕರ್ಯವನ್ನು ಪೂರ್ಣಗೊಳಿಸುತ್ತಾರೆ. ಅದಾದ ನಂತರ ನಾವೆಲ್ಲರೂ ಕೂಡ ವಿಶೇಷವಾಗಿ ಅಗ್ನಿ ಪ್ರತಿಷ್ಠೆ ಅನ್ನುವ ಕೈಂಕರ್ಯವನ್ನು ನೋಡ್ತೇವೆ. ಅಗ್ನಿ ಪ್ರತಿಷ್ಠೆಯ ನಂತರ ಮಂಗಳಕರವಾದ ಮಾಂಗಲ್ಯ ಪೂಜೆಯನ್ನು ಮಾಡಿ ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕೊರಳಿಗೆ ಮಾಂಗಲ್ಯದ ಧಾರಣೆ, ಕರ್ಪೂರ ನೀರಾಜನ, ಮಾಲಾ ಪರಿವರ್ತನೆ, ಅಕ್ಷತಾರೋಪಣೆ ಎಲ್ಲ ಕೈಂಕರ್ಯಗಳನ್ನು ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸ್ತಾ ಇದ್ದರೆ ಅದನ್ನು ಕೇಳುತ್ತಾ ನಾವೆಲ್ಲರೂ ವೀಕ್ಷಿಸಲಿದ್ದೇವೆ. ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರು ಸಕಲ ವೇದಗಳ ಆಗಮಗಳ ಅಭಿಮಾನಿನಿಯಾದ ಕಾರಣ ತಮ್ಮ ಈ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಸಂದರ್ಭದಲ್ಲಿ ವೇದ ಪಂಡಿತರಿಂದ ವೇದ ಪಾರಾಯಣ ರೂಪವಾದ ಸೇವೆಯನ್ನು ಪಡೆದುಕೊಳ್ಳುತ್ತಾರೆ. ಆ ವೇದ ಮಂತ್ರಗಳನ್ನು ಕೇಳುತ್ತಾ ನಾವೆಲ್ಲರೂ ಕೂಡ ಈ ವಿಶಿಷ್ಟವಾದಂತಹ ಉತ್ಸವವನ್ನು ಕಲ್ಯಾಣೋತ್ಸವವನ್ನು ವೀಕ್ಷಿಸಿ ಕೃತಕೃತ್ಯರಾಗೋಣ. ಪದ್ಮಾವತಿ ಹೃದಯವಲ್ಲಭ ಗೋವಿಂದ ಗೋವಿಂದ. ಪದ್ಮಾವತ್ಯೈ ನಮಃ. ಯಮೋ ರಾಜ ಪ್ರಮಣಾಭಿಪುನಾತು ಜಾತವೇದ ಮೋರ್ಜಯಂತ್ಯಾ ಪುನಾತು ಭವೋದ್ಭವಸ್ಸುವಃ ತತ್ಸಂಯೋರಾವೃಣೀಮಹೇ ಗಾತುಂ ಯಜ್ಞಾಯ ಗಾತುಂ ಯಜ್ಞಪದಯೇ ದೈವೀ ಸ್ವಸ್ತಿರಸ್ತು ನಃ ಸ್ವಸ್ತಿರ್ಮಾನುಷೇಭ್ಯಃ ಊರ್ಧ್ವಂಜಿಗಾತು ಭೇಷಜಂ ಶನ್ನೋ ಅಸ್ತು ದ್ವಿಪದೇ ಸಂಚತುಷ್ಪದೇ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ.
प्रायन्तः एव संवत्सरैति संवत्सरे प्रतीति तिष्ठन्ति तस्य त्रीणि च शतानि षष्टिः च स्तोत्रियाः तावतीः संवत्सरस्येति संवत्सरस्य रात्रयः उभे इति एव संवत्सरस्येति संवत्सरस्य रूपे इति आप्नुवन्ति ते सर्गस्थित्या इति सिच्चैः अरिष्ट्यै उत्तरैरिच्यतुतरैः अहाभिरिच्यहाभिः चरन्ति षडः इति षड् अहाः भवन्ति षड् वै ऋतवः संवत्सर इति संवत्सरः ऋतुषु एव संवत्सर इति संवत्सरे प्रतीति तिष्ठन्ति गौः च आयुः च मध्यतः सोमो भवतः संवत्सरस्येति संवत्सरस्य एव तद् मिथुनं मध्यतः दधति प्रजननायेति प्रजननाय ज्योतिः अभितः भवति विमोचनमिति विमोचनम् एव तद् छन्दागुंसि एव तद् विमोकमिति विमोकमुयन्ति अथो इति उभयतो ज्योतिषेत्युभयतः ज्योतिषा एव षडहेनेति षडहेन सुवर्गमिति सुवहागं लोकं यन्ति ब्रह्मवादन इति ब्रह्मवादिनः वदन्ति आसते केन यन्ति इति देवयानेनेति देवयानेन पथा इति ब्रूयात् छन्दागुंसि वै देवयान इति देवयानः पञ्चाः गायत्री द्रष्टुः जगति ज्योतिः वै गायत्री गौः द्रष्टुः आयुः जगति यत् एते सोमाः भवन्ति देवयानेनेति देवयानेन एव तत् पथायन्ति समानं सामा भवति देवलोक इति देवलोकः वै सामा देवलोकादिति देवलोकात् देवानायन्ति अन्यान्या इत्यन्याः अन्याः ऋचः भवन्ति मनुष्यलोक इति मनुष्यलोकः वै ऋचः मनुष्यलोकादिति मनुष्यलोकात् एव अन्यमन्यमित्यन्यम् अन्यम् देवलोकमिति देवलोकम् अभ्यारोहन्त इत्यभिरोहन्तः यन्ति अभिवर्त इत्यभिवर्ता ब्रह्मसाममिति ब्रह्मसामं भवति स्वर्गस्येति सुवहागस्य लोकस्य अभिवृत्या इत्यभिवृत्तिः अभिजिदित्यभिजित् भवति स्वर्गस्येति सुवहागस्य लोकस्य अभिजित्या इत्यभिजित्यैः विश्वजिदिति विश्वाजित् भवति विश्वस्याजित्यैः मासि मासीति मासि मासि पृष्ठानि उपेति यन्ति मासि मासीति मासि मासि अधिग्राह्या इत्यधिग्राह्याः गृह्यन्ते मासि मासीति मासि मासि एव वीर्यं दधति मासां प्रतिष्ठित्या इति प्रतिष्ठित्यैः उपरिष्टात् मासां पृष्ठानि उपेति यन्ति तस्मात् उपरिष्टात् औषधयः फलं गृह्णन्ति गावः वै एतत् सत्रम् आसदा शृङ्गाः सतीः शृङ्गानि सुशासन्तीः तासां दशमासाः निषन्ना इति निषन्नाः आसन् अथ शृङ्गानि अजायन्त ताः अब्रुवन् अरात्मा उदिति तिष्ठा मा अवेति तं कामम् अरुत्स्महि येन कामेनान्यशदामेति अशदामा इति तासां भूतु वै अब्रुवन् अर्धाः वा यावतीः वा आसामहै एव इमौ द्वादशौ मासौ संवत्सरमिति संवत्सरं सम्पाद्येति सम्पाद्यावदिति तिष्ठामा इति तासां द्वादशे मासि शृङ्गानि प्रेति अवर्तन्त श्रद्धयेति श्रद्धया वा अश्रद्धयेत्यश्रद्धया वा आह इमाः याः तु पराः उभयः वावताः आप्नुवन् याः च शृङ्गानि असन्वन् याः च ऊर्जम् अवारुन्धतेत्यवा अरुन्धता रुध्नोति दशस्विति दशासु मासु उत्तिष्ठन्नित्यतो तिष्ठन् रुध्नोति द्वादशस्विति द्वादशासु यः एवं वेद पदेन खलु वै एते यन्ति विन्दति खलु वै पदेन यन् तत् वै एतत् ऋद्धम् अयनं तस्मात् एतत् गोसनीति गोसनि प्रथमे मासि पृष्ठानि उपेति यन्ति मध्यमे उपेति यन्ति उत्तम इत्युत्तमे उपेति यन्ति तत् आहूजां वै त्रिः एकस्य अन्ना उपसीदन्ति इत्युपासीदन्ति चक्रं वै सा अपराभ्यां दोहाभ्यां दुहे अथ कुतः सा धोक्षते यां द्वादश कृत्वः उपसीदन्ति इत्युपासीदन्ति इति संवत्सरमिति संवत्सरम्
सम्पाद्येति सम्पाद्य उत्तमैच्युतमे मासी सकृत् पृष्ठानि उपेति यो तद् यजमानाः यज्ञम् पशून् अवेति रुन्धते समुद्रं वै एते अनवारम् अपारं प्रेति प्लवन्ते ये संवत्सरमिति संवत्सरम् उपयन्ति इत्युपायन्ति यत् बृहद्रथन्तरे इति बृहत् रथन्तरे अन्वर्जयुरित्यनो अर्जयो यथा मध्ये समुद्रस्य प्लवम् अन्वर्जयुरित्यनो अर्जयो तादृक् तत् अनुत्सर्गमित्यनुत्सर्गम् बृहद्रथन्तराभ्यामिति बृहत् रथन्तराभ्याम् इत्वा प्रतिष्ठामिति प्रतिष्ठां गच्छन्ति सर्वेभ्यः वै कामेभ्यः सन्धिरिति सन्धिः दुहे एतत् यजमानाः सर्वान् कामान् अवेति रुन्धते सामान्यः ऋचः भवन्ति मनुष्यलोक इति मनुष्यलोकः वै ऋचः मनुष्यलोकादिति मनुष्यलोकात् एव नायन्ति अन्यदन्यदित्यन्यत् अन्यत् सामा भवति देवलोक इति देवलोकः वै सामा देवलोकादिति देवलोकात् एव अन्यमन्यमित्यन्यम् अन्यं मनुष्यलोकमिति मनुष्यलोकं प्रत्यवरोहन्त इति प्रति अवरोहन्तः यन्ति जगतीम् अग्रे वेति यन्ति जगतीं वै छन्दागंसि प्रत्यवरोहन्ति इति प्रति अवरोहन्ति आक्रयणं ग्रहाः बृहत् पृष्ठानि त्रयस्त्रिगंसमिति त्रयः त्रिगंसम् स्तोमाः तस्मात् जायागंसं गणीयान् प्रत्यवरोहति इति प्रति अवरोहति वैश्वकर्मण इति वैश्वकर्मणः गृह्यते विश्वानि एव तेन कर्माणि यजमानाः वेति रुन्धते आदित्यः गृह्यते यं वै अदितिः अस्याम् एव प्रतीति तिष्ठन्ति अन्योन्यैत्यन्यः अन्यः गृह्यते इति मिथुनत्वायेति मिथुनत्वाय प्रजात्या इति प्राजाति अवान्तरमित्यवान्तरं वै दशरात्रेणेति दशरात्रेण प्रजापतिरिति प्रजापतिः प्रेति अजायतायत् दशरात्र इति दशरात्रः भवति प्रजा इति प्रजाः एव तत् यजमानाः सृजन्ते एतामः वै उदङ्गा सौल्बायिनः सत्रस्य ऋद्धिम् उवाच यत् दशरात्र इति दशरात्रः यत् दशरात्र इति दशरात्रः भवति सत्रस्य ऋद्ध्यै असो इति यत् एव पूर्वेषु आहस्तित्यः असो विलोमेति विलोमा क्रियते तस्य एव येषां शान्तिः यदि सोमो संसुता अनुवाकं पाकुर्यादित्युपाकुर्यात् पूर्वः वाचं पूर्वः देवताः पूर्वः छन्दागंसि वृङ्क्ते प्रषण्वतीमिति प्रषण्वतीं प्रतिपदमिति प्रतिपदं कुर्यात् प्रातः सवनादिति प्रातः सवनात् एव येषाम् इन्द्रं वृङ्क्ते अथो इति खलु आहुः सवनमुखे सवनमुखे इति सवनमुखे सवनमुखे कार्या इति सवनमुखात् सवनमुखादिति सवनमुखात् सवनमुखात् एव येषाम् इन्द्रं वृङ्क्ते संवेशायेति संवेशाय उपवेशायेत्युपवेशाय गायत्र्याः दृष्टवः जगत्याः अनुष्टव इत्यनुष्टवः पञ्चाः अभिभूत्या इत्यभिभूति स्वाहा छन्दागंसि वै संवेश इति संवेशः उपवेश इत्युपवेशः छन्दोपरिति छन्दः एव येषाम् छन्दागंसि वृङ्क्ते एष जनीयमिति स जनीयं सस्यं विहव्यमिति विहव्यं सस्यम् अगस्त्यस्य कया सुभीयमिति कया सुभीयं सस्यं एतावत् वै अस्ति यावत् एतत् यावत् एव अस्ति तत् येषां वृङ्क्ते यदि प्रातः सवन इति प्रातः सवने कलशः जीर्येत वैष्णवेषु शिपिविष्टवतीष्विति शिपिविष्टवतीषु सुवीरन् यत् वै यज्ञस्य अतिरिच्यत इत्यतिरिच्यते विष्णुः तत् शिपिविष्टमिति शिपिविष्टम् अभियतीतिरिच्यते तत् विष्णुः शिपिविष्ट इति शिपिविष्टः अतिरिक्त इत्यतिरिक्ते एव अतिरिक्तमित्यतिरिक्तं दधाति अथो इति अतिरिक्तेनेत्यतिरिक्तेन एव अतिरिक्तमित्यतिरिक्तम् आप्त्वा अवेति रुन्धते यदि मध्यन्दिने दीर्येता वषट्कारनिधनमिति वषट्कारा निधनं सामा कुर्युः वषट्कार इति वषट्कारः वै यज्ञस्य
प्रतिष्ठेति प्रतिष्ठा प्रतिष्ठामिति प्रतिष्ठाम् एव एनत् गमयन्ति यदि तृतीय सवने इति तृतीय सवने एतत् एव षडहैरिति षड् अहैः मासान् सम्पाद्येति सम्पाद्य अहावदिति सृजन्ति षडहैरिति षड् अहैः मासान् सम्पश्यन्तीति सम्पश्यन्ति अर्धमासैरित्यर्धमासैः मासान् सम्पाद्येति सम्पाद्य अहः उदिति सृजन्ति अर्धमासैरित्यर्धमासैः मासान् सम्पश्यन्तीति पश्यन्ति अमावास्येत्यमावास्यया मासान् सम्पाद्येति सम्पाद्य अहः उदिति सृजन्ति अमावास्येत्यमावास्यया अमावास्येत्यमावास्या मासान् सम्पाद्येति सम्पाद्य अहः उदिति सृजन्ति अमावास्येत्यमावास्यया हि मासान् सम्पश्यन्तीति सम्पश्यन्ति पौर्णमास्येति पौर्णमास्या मासान् सम्पाद्येति सम्पाद्य अहः उदिति सृजन्ति पौर्णमास्येति पौर्णमास्या हि मासान् सम्पश्यन्तीति सम्पश्यन्ति यः वै पूर्णे आसिञ्चतीत्या आसिञ्चति परेति सिञ्चति परेति सः सिञ्चति यः पूर्णात् उदचतीत्युत अचति प्राणमिति प्राणम् अस्मिन् सः दधाति यत् पौर्णमास्येति पौर्णमास्या मासान् सम्पाद्येति सम्पाद्य अहः सृजन्ति सृजन्ति संवत्सरायेति संवत्सराय एव तत् प्राणमिति प्राणं दधति तत् अन्विति सत्रिणः प्रेति अनन्ति यद् अहः न उत्सृजेयुरित्युत् सृजेयुः यथा धृतिः उपनद्धैत्युपनद्धः विपदतीति विपदति एवं संवत्सर इति संवत्सरः वीति पदेत् आर्तिं येति ऋच्छेयुः यत् पौर्णमास्येति पौर्णमास्या मासान् सम्पाद्येति सम्पाद्य अहः उत्सृजन्तीत्युत् सृजन्ति संवत्सरायेति संवत्सराय एव तत् उदानमित्युत् अनं दधति तत् अन्विति सत्रिणः उदिति सम्पाद्येति सम्पाद्याः उत्सृजन्तीत्युत् सृजन्ति देवानां येवा तत् यज्ञेन यज्ञं प्रत्यवरोहन्तीति प्रति अवरोहन्ति वीति वै एतत् यज्ञं चिन्तन्ति यत् षडः सन्ततमिति षडः सन्ततं सन्तम् अथ अहः उत्सृजन्तीत्युत् सृजन्ति प्राजापत्यमिति प्राजापत्यं पशुं येति लभन्ते प्रजापतिरिति प्रजापतिः सर्वाः देवताः देवताभिः एव यज्ञं समिति तन्वन्ति यन्ति वै एते सवनात् ये अहः उत्सृजन्तीत्युत् सृजन्ति तुरीयं खलु वै एतत् सवनं यत् सान्नाय्यमिति सान्नाय्यं यत् सान्नाय्यमिति सान्नाय्यं भवति तेन एव सवनात् नायन्ति समुपहूयेत समुपहूय भक्षयन्ति एतत् सोमपीठा इत्येतत् सोमपीठाः हि एतर्हि यथायतनमिति यथा आयतनं वै एतेषां सवनभाज इति सवनभाजः देवताः गच्छन्ति ये अहः
उत्सृजन्ति च्युत्सृजन्ति अनुसवनमित्यनुसवनं पुरोडासान् निरति भवन्ति यथा यतनादिति यथा आयतनात् एव सवनभाज इति सवनभाजः देवताः अवेति रुन्धते अष्टाकपालानित्यष्टाकपालान् प्रातः सवन इति प्रातः सवने एकादशकपालानित्येकादशकपालान् माध्यन्दिने सवने द्वादशकपालानिति द्वादशकपालान् तृतीयसवन इति तृतीयसवने छन्दागंसि एव आप्त्वा अवेति रुन्धते वैश्वदेवमिति वैश्वदेवं चरं तृतीयसवन इति तृतीयसवने निरति भवन्ति वैश्वदेवमिति वैश्वदेवं वै तृतीयसवनमिति तृतीयसवनं तेन एव तृतीयसवनादिति तृतीयसवनात् नायन्ति उत्सृज्य इत्युत्सृज्य न उत्सृज्य इत्युत्सृज्य इति मीमागं सन्ते ब्रह्मवादिन इति ब्रह्मवादिनः तत् उ आहुः सृज्यमित्युत्सृज्यम् एव इति अमावास्यायामित्यमावास्यायां च पौर्णमास्यामिति पौर्णमास्यां च उत्सृज्यमित्युत्सृज्यम् इति आहुः एते इति हि यज्ञं महतः इति ते इति तु वा न उत्सृज्ये इत्युत्सृज्ये इति आहुः ये इति अवान्तरमित्यवा अन्तरं यज्ञं भेजते इति या प्रथमा यष्टके दिवि अष्टका तस्याम् उत्सृज्यमित्युत्सृज्यम् इति आहुः एषः वै मासः विसर इति विसरः इति न आदिष्टमित्यादिष्टम् उदिति सृजेयुः यद् आदिष्टमित्यादिष्टम् उत्सृजेयुरित्युत्सृजेयुः यादृशे पुनः पर्याप्लाव इति परि आप्लावे मध्ये षडहस्येति षड् अहस्यां सम्पद्येतेति सम्पद्येत षडहैरिति षड् अहैः हि मासान् सम्पाद्येति सम्पाद्य यद् सप्तमम् अहः अस्मिन् उदिति सृजेयुः तत् अग्नये वसुमत इति वसुमते पुरोडासम् अष्टाकपालमित्यष्टाकपालं निरति वपेयुः ऐन्द्रं दधि इन्द्राय मरुत्वते पुरोडासम् एकादशकपालमित्येकादशकपालं वैश्वदेवमिति वैश्वदेवं द्वादशकपालमिति द्वादशकपालम् अग्नेः वै वसुमत इति वसुमतः प्रातः सवनमिति प्रातः सवनं यद् अग्नये वसुमत इति वसुमते पुरोडासम् अष्टाकपालमित्यष्टाकपालं निर्वपन्ति इति निवपन्ति देवताम् एव तत् भागिनीं कुर्वन्ति सवनम् अष्टाभिः वेदीयन्ति यद् ऐन्द्रं दधि भवति इन्द्रम् एव तत् भागधेयादिति भागधेयात् नाच्यावयन्ति इन्द्रस्य वै मरुत्वतः माध्यन्दिनं सवनं यद् इन्द्राय मरुत्वते पुरोडासम् एकादशकपालमित्येकादशकपालं निर्वपन्ति इति निवपन्ति देवताम् एव तत् भागिनीं कुर्वन्ति सवनम् एकादशभिरित्येकादशाभिः वेदीयन्ति विश्वेषां वै देवानां र्भुमतामित्यर्भुमतां तृतीयसवनमिति तृतीयसवनं यद् वैश्वदेवमिति वैश्वदेवं द्वादशकपालमिति द्वादशकपालं निर्वपन्ति इति निवपन्ति देवताः एव तत् भागिनीः कुर्वन्ति सवनं द्वादशभिरिति द्वादशभिः उपेदीयन्ति प्राजापत्यमिति प्राजापत्यं पशुं येति लभन्ते यज्ञः वै प्रजापतिरिति प्रजापतिः यज्ञस्य अननुसर्गायेत्यननुसर्गाय अभिवर्त इत्यभिवर्तः इतः षट् मासः ब्रह्मसाममिति ब्रह्मसामं भवति ब्रह्मा वै अभिवर्त इत्यभिवर्तः ब्रह्मणा एव तत् स्वर्गमिति सुवहागं लोकम् अभिवर्तयन्त इत्यभिवर्तयन्तः यन्ति प्रतिकूलमिति प्रतिकूलम् इव हि इतः सुवर्ग इति सुवहागः लोकः इन्द्रक्रतुं नः येति भरा पिता पुत्रेभ्यः यथा शिक्षा नः अस्मिन् पुरुहूतेति पुरुहूतायामनि जीवाः ज्योतिः असीमहि इति अमुतः आयतामित्यायतां षट् मासः ब्रह्मसाममिति ब्रह्मसामं भवति अयं वै लोकः ज्योतिः प्रजेति प्राजा ज्योतिः
इमम् एव तत् लोकम् पश्यन्तः अभिवदन्त इत्यभिवदन्तः ये दीयन्ति देवानां वै अन्तम् जग्मुषाम् इन्द्रियम् वीर्यम् अपेति अक्रामत् तत् क्रोशेनावेति अरुन्धता तत् क्रोशस्य क्रोशत्वमिति क्रोशत्वम् यत् क्रोशेन चात्वालस्यान्ते स्तुवन्ति यज्ञस्य एव अन्तम् गत्वा इन्द्रियम् वीर्यम् अवेति रुन्धते सत्रस्यध्या आहवनीयस्येत्याहवनीयस्यान्ते स्तुवन्ति अग्निम् एव उपद्रष्टारमित्युपद्रष्टारम् कृत्वा ऋद्धिम् वेदीयन्ति प्रजापतेर्हृदयेन हविर्धान इति हविधाने अन्तः स्तुवन्ति प्रेमाणम् एव अस्य गच्छन्ति श्लोकेन पुरस्तात् सदसः स्तुवन्ति अनुश्लोकेनेत्यनुश्लोकेन पश्चात् यज्ञस्य एव अन्तम् गत्वा श्लोकभाज इति श्लोकभाजः भवन्ति नवभिरिति नवाभिः अध्वर्युः उदिति गायति नवा वै पुरुषे प्राणा इति प्राणाः प्राणानिति प्राणान् एव यजमानेषु दधाति सर्वाः ऐन्द्रियः भवन्ति प्राणेषु इति प्राणेषु एव इन्द्रियं दधति अप्रतिहृताभिरित्यप्रतिहृताभिः उदिति गायति तस्मात् पुरुषः सर्वाणि अन्यानि शीर्ष्णः अङ्गानि प्रतीति अचति शिरः एव न पञ्चदशमिति पञ्चदशम् रथन्तरमिति रथन्तरं भवति इन्द्रियम् एव अवेति रुन्धते सप्तदशमिति सप्तदशम् बृहत् अन्नाद्यस्येत्यन्नाद्यस्यावरुद्ध्या इत्यवरुद्धैः अथो इति प्रेति एव तेन जायन्ते एकविगंसमित्येकविगंसं भद्रं द्विपदास्विति द्विपदासु प्रतिष्ठित्य इति प्रतिष्ठित्यै पत्न्यः उपेति गायन्ति मिथुनत्वायेति मिथुनत्वाय प्रजात्या इति प्राजात्यै प्रजापतिरिति प्रजापतिः पशून् असृजत सः अकामयत आसाम् अहं राज्यं परितीयाम् इति दासाम् राजनेन एव राज्यं परिति ऐते तत् राजनस्य राजनत्वमिति राजनत्वं यत् राजनं भवति प्रजानामिति प्रजानाम् एव तत् यजमानाः राज्यं परिदीयन्ति पञ्चविगंसमिति पञ्चविगंसं भवति प्रजापतेरिति प्रजापतेः आप्ति पञ्चभिरिति पञ्चभिः तिष्ठन्तः स्तुवन्ति देवलोकमिति देवलोकम् एव अभीति जयन्ति पञ्चभिरिति पञ्चभिः आसीनाः मनुष्यलोकमिति मनुष्यलोकम् एव अभीति जयन्ति तथा समिति भज्यन्ते एतसा अक्षरेति तथा अक्षरा विराटिति विराट् अन्नं विराटिति विराट् विराजेति विराजा एव अन्नाद्यमित्यन्नाद्यम् अवेति रुन्धते पञ्चधेति पञ्चधा विनिषद्येति विनिषद्या स्तुवन्ति पञ्चादिशः दिक्षु एव प्रतीति तिष्ठन्ति एकैकयेत्येकया एकया अस्तुतया समायन्ति समायन्ति दिग्भ्यैति दिग्भ्यः एव अन्नाद्यमित्यन्नाद्यं समिति भरन्ति ताभिः उद्गातेत्युतु गाता उदिति गायति दिग्भ्यैति दिग्भ्यः एव अन्नाद्यमित्यन्नाद्यं संभृत्येति संभृत्य तेजः आत्मन् दधते तस्मात् एकः प्राण इति प्राणः सर्वाणि अङ्गानि अवति अथो इति यथा सुपर्ण इति सुपर्णः उत्पतिष्यन्नित्युतुपतिष्यन् शिरः उत्तममित्युतुतमम् एवम् एव तत् यजमानाः प्रजानामिति प्रजानाम् उत्तमा इत्युतुतमाः भवन्ति आसन्दीमित्या आसन्दीम् उद्गातेत्युतो गाता येति रोहति साम्राज्यमिति साम्राज्यम् एव गच्छन्ति प्लेङ्खम् होदानागस्य एव पृष्ठं रोहन्ति कूर्चौ अध्वर्योः प्रत्नस्य एव विष्टपं गच्छन्ति एतावन्तः वै देवलोका इति देवालोकाः तेषु एव यथा पूर्वमिति यथा पूर्वं प्रतीति तिष्ठन्ति अथो इति आक्रमणमित्याक्रमणम् एव तत् सेतुं यजमानाः कुर्वते स्वर्गस्य सुवहागस्य लोकस्य समट्या इति
अष्टि रोचनो रोचमानः शोभनः शोभमान कल्याणः శోభనాలు నీకు నతనికి తగును నెలమూడు శోభనాలు నీకు నతనికి తగును కలకాలము నిత్య కళ్యాణమమ్మ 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 శోభనాలు నీకు నతనికి తగును కలకాలము నిత్య కళ్యాణమమ్మ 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 రామవు చామన వర్ణమతడు చామవు నీవు రామనామమతనిది రామవు నీవైతేను చామన వర్ణమతడు చామవు నీవు వామనుడందురతని వామనయనవు నీవు వామనుడందురతని వామనయనవు నీవు ప్రేమ భూమికిద్దరికి పేరు బలమొకటే కళ్యాణమమ్మ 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 హరి పేరాతనికి హరినే క్షణవు నీవు కరిగా చెదాను నీవు కరియానవు హరి పేరాతనికి హరినే క్షణవు నీవు కరిగా చెదాను నీవు కరియానవు సరి జలధి శాయి జలధి కన్యవు నీవు సరి జలధి శాయి జలధి కన్యవు నీవు బెరసి మీ ఇద్దరికి పేరు బలమొకటే కళ్యాణమమ్మ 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 కళ్యాణమమ్మ
జలజముఖివి నీవు అలమేలు మంగవు నిన్నలమే తాను జలజనాభుడతడు జలజముఖివి నీవు అలమేలు మంగవు నిన్నలమే తాను ఇలలో శ్రీ వెంకటేశుడిటు నిన్ను రానమోచే ఇలలో శ్రీ వెంకటేశుడిటు నిన్ను రానమోచే పిలిచి పేరు చెప్పే పేరు బలమొకటే కళ్యాణమమ్మ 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 నెలమూడు శోభనాలు నీకు నతనికి తగును కలకాలము నిత్స కళ్యాణమమ్మ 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 కళ్యాణమమ్మ
अर्क्येण वै सहस्रस इति सहस्रासः प्रजापतिरिति प्रजापतिः प्रजा इति प्रजाः असृजताभ्यः इलां देनाइरां लोताम् अवेदि अरुन्धायत् अर्क्यं भवति प्रजा इति प्रजाः एवा तद् यजमानाः सृजन्ते इलान्तं भवति प्रजाभ्यः इति प्रजाभ्यः एवा सृष्टाभ्यः इरां लोताम् अवेदि रुन्धते यां समां सत्रं समृद्धमिति समृद्धं क्षोदुकाः तां समां प्रजा इति प्रजाः इषं हि आसाम् ऊर्जम् आददते यां समां यर्धमिति विरुद्धम् अक्षोदुकाः तां समां प्रजा इति प्रजाः न हि आसाम् इषम् ऊर्जम् आददत इत्याददते उत्क्रोधमिच्छतु क्रोधं कुर्वते यथा बन्धात् मुमुचानाः उत्क्रोधमिच्छतु क्रोधं कुर्वते एवं एवातद् यजमानाः देवबन्धादिति देवबन्धात् मुमुचानाः उत्क्रोधमिच्छतु क्रोधं कुर्वते इषम् ऊर्जम् आत्मन्यदधानाः बाणः सततन्तुरिति सदा तन्तुः भवति सदायुरिति सदा आयुः पुरुषः सतेन्द्रिय इति सदा इन्द्रियः आयुषि एव इन्द्रिये प्रतीति तिष्ठन्ति आजिं धावन्ति अनभिजितस्येत्यनभिजितस्याभिजित्यायित्यभिजित्यै दुन्दुभेन समाघ्नन्तीति समाघ्नन्ति परमा वै एषा वाक्या दुन्दुभौ परमाम् एव पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुति सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा చూడరమ్మ సతులాల శోభాన పాడరమ్మ చూడరమ్మ సతులాల శోభాన పాడరమ్మ కూడున్నది కూడున్నది పతి చూడి కుడుతనాంచారి చూడరమ్మ సతులాల శోభాన పాడరమ్మ కూడున్నది పతి చూడి కుడుతనాంచారి శోభాని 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 మహాలక్ష్మియట సింగారాలకే మరుదు కాముని తల్లియట చక్కదనాలకే మరుదు శ్రీ మహాలక్ష్మియట సింగారాలకే మరుదు కాముని తల్లియట చక్కదనాలకే మరుదు సోమునితో బుట్టువట సొంపు కళలకే మరుదు సోమునితో బుట్టువట సొంపు కళలకే మరుదు కోమలాంగి ఈ చూడి కుడుతనాంచారి సోమునితో బుట్టువట సొంపు కళలకే మరుదు కోమలాంగి ఈ చూడి కుడుతనాంచారి